जीवनमुक्तानन्दलहरी। पुरे पौरान् पश्यन्नरयुवतीनामाकृतिमयान् सुवेशान् स्वर्णालङ्करणकलितांश्चित्रसदृशान् स्वयं साक्षाद्दृष्टेत्यपि च कलयन् स्थैः सह रमन् मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः। वने वृक्षान् पश्यन् दलफलभरान् नम्रशिखान् घनच्छायाच्छन्नान् बहुलकलकूजद्विजगणान् भजन् घस्रो रात्रादवनितलकल्पैकशयनो मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः। कदाचित् प्रासादे क्वचिदपि च सौधेषु धनिनां कदा काले शैले क्वचिदपि च कूलेषु सरितां कुटीरे दान्तानां मुनिजनवराणामपि वसन् मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः। क्वचित् बालैः सार्धं करतलजतालैः सहसितैः क्वचित् तारुण्यालङ्कृत नरवधूभिः सह रमन् क्वचित् वृद्धैश्चिन्ताकुलितहृदयैश्चापि विलपन् मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः। कदाचित् विद्यद्भिः विविधिषुभिरत्यन्तनिरतैः कदाचित् काव्यालङ्कृतिरसरसालैः कविवरैः कदाचित् सत्तर्कैरनुमितिपरस्तार्किकवरैः मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः। कदा ध्यानाभ्यासैः क्वचिदपि सपर्यां विकसितैः सुगन्धैः सत्पुष्पैः क्वचिदपि दलैरेव विमलैः प्रकुर्वन् देवस्य प्रमुदितमनः सन्नतिपरो मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः। शिवायाः शम्भोर्वा क्वचिदपि च विष्णोरपि कदा गणाध्यक्षस्यापि प्रकटितवरस्यापि च कदा पठन् वै नामालिं नयनरचितानन्दसरितो मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः। कदा गङ्गाम्भोभिः क्वचिदपि च कूपोत्थसलिलैः क्वचित् कासारोत्तैः क्वचिदपि सदुष्णैश्च शिशिरैः भजन् स्नानं भूत्या क्वचिदपि च कर्पूरनिभया मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः। कदाचित् जागर्त्यां विषयकरणैः संव्यवहरन् कदाचित् स्वप्नस्थानापि च विषयानेव च भजन् कदाचित् सौषुप्तं सुखमनुभवन्नेव सततं मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः। कदाप्याशावासाः क्वचिदपि च दिव्याम्बरधरः क्वचित् पञ्चास्योत्थां त्वचमपि दधानः कटितटे मनस्वी निस्सङ्गः सुजनहृदयानन्दजनको मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः। कदाचित् सत्त्वस्थः क्वचिदपि रजो वृत्तिसुगतः तमो वृत्तिः क्वापि त्रितयरहितः क्वापि च पुनः कदाचित् संसारी श्रुतिपथविहारी क्वचिदहो मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः। कदाचिन्मौनस्थः क्वचिदपि च वाग्वादनिरतः कदाचित् स्वानन्दे हसति रभसस्त्यक्तवचनः
कदाचित् लोकानां व्यवहृतिसमालोकनपरो मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः कदाचित् शक्तीनां विकचमुखपद्मेषु कमलं क्षिपन्तासां क्वापि स्वयमपि च गृह्णन् स्वमुखतः तदद्वैतं रूपं निजपरविहीनं प्रकटयन् मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः क्वचित् शैवैः सार्धं क्वचिदपि च शाकैः सह वसन् क्वचिदपि च शाक्तैः सह वसन् कदा विष्णोर्भक्तैः क्वचिदपि च सौरैः सह वसन् कदा गाणापत्यैर्गतसकलभेदोद्वयतया मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः निराकारं क्वापि क्वचिदपि च साकारममलं निजं शैवं रूपं विविधगुणभेदान बहुधा कदाश्चर्यं पश्यन् किमिदमिति हृष्यन्नपि कदा मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः कदाद्वैतं पश्यन्नखिलमपि सत्यं शिवमयं महावाक्यार्थानामवगति समभ्यासवशतः गतद्वैताभासः शिव शिव शिवेत्येव विलपन् मुनिर्न व्यामोहं भजति गुरुदीक्षाक्षततमाः इति श्रीमदादिशङ्कराचार्य विरचित जीवनमुक्तानन्दलहरी।